मैत्रेय उवाच पितृभ्यां प्रस्थिते साध्वी पतिमिङ्गितकोविदा नित्यं पर्यचरत्प्रीत्या भवानीव भवं प्रभुम् विस्रम्भेणात्मशौचेन गौरवेण दमेन च शुश्रूषया सौहृदेन वाचा मधुरया प्रभो विसृज्य कामन्दम्भं च द्वेषं लोभमघं मदम् अप्रमत्तोद्यता नित्यं तेजीयां समतोषयत् स वै देवर्षिवर्यस्तां मानवीं समनुव्रताम् दैवाद्गरीयसः पत्युराशासानां महाशिषः कालेन भूयसा क्षामां कर्षितां व्रतचर्यया प्रेमगद्गदया वाचा पीडितः कृपया ब्रवीत् तुष्टोऽहमद्य तव मानविमानदाया शुश्रूषया परमया परया च भक्त्या यो देहिनामयमतीव सुहृत् स्वदेहो नापेक्षितः समुचितं क्षपितुं यदर्थे या मे स्वधर्मनिरतस्य तपः समाधिविद्यात्मयोगविजिता भगवत्प्रसादात् तामेव ते तदनुभावनया वरुद्धान् दृष्टिं प्रपश्य वितराम्यभयामशोकाम् अन्ये पुनर्भगवतो भ्रुव उद्विजृम्भविभ्रंशितार्थरचनाः किमुरुक्रमस्य सिद्धासि भुङ्क्ष्व विभवान् निजधर्मदोहान् दिव्यान् नरैर्दुरधिगान् नृपविक्रियाभिः मैत्रेय उवाच एवं ब्रुवाणमबलाखिलयोगमाया विद्याविचक्षणमवेत्यगताधिरासीत् सप्रश्रयप्रणयविह्वलया गिरैषा व्रीडावलोकविलसद्धसिताननाः देवहूतिरुवाच राद्धन्तवद्विजवृषैतदमोघयोगमायाधिपे त्वयि विभो तदवैमि भर्तः यस्तेऽभ्यधायि समयः सकृदङ्गसङ्गो भूयाद्वरीयसि गुणप्रसवः सतीनाम् तत्रेति कृत्यमुपशिक्ष यथोपदेशं येनैष मे कर्षितोतिरिरंसयात्मा सिद्ध्येत ते कृतमनो भवधर्षितायाः कामस्तदीश भवनं सदृशं विचक्ष्व मैत्रेय उवाच प्रियायाः प्रियमन्विच्छन् कर्दमो योगमास्थितः विमानं कामगं क्षत्तस्तर्ह्येवाविरचीकरत् सर्वकामदुघं दिव्यं सर्वरत्नसमन्वितं सर्वर्ध्युपचयोदर्कं मणिस्तम्भैरुपस्कृतं दिव्योपस्करणोपेतं सर्वकालसुखावहं पट्टिकाभिर्विचित्राभिः पताकाभिरलङ्कृतं स्रग्भिर्विचित्रमालाभिर्मञ्जुसिञ्जत्षडङ्घ्रिभिः दुकूलक्षौमकौशेयैर्नानावस्त्रैर्विराजितम् उपर्युपरि विन्यस्तनिलयेषु पृथक् पृथक् कृप्तैः कशिपुभिः कान्तं पर्यङ्कव्यजनासनैः तत्र तत्र विनिक्षिप्तनानाशिल्पोपशोभितम् महामरकतस्थल्या विद्रुमवेदिभिः द्वासु विद्रुमदेहल्या भातं वज्रकपाटिमत् शिखरेष्विन्द्रनीलेषु हेमकुम्भैरधिष्ठितम् चक्षुष्मत्पद्मरागाद्यैर्वज्रभित्तिषु निर्मितैः जुष्टं विचित्रवैतानैर्महार्हैर्हेमतोरणैः हंसपारावतव्रातैस्तत्र तत्र निकूजितम् कृत्रिमान् मन्यमानैः स्वानधिरुह्याधिरुह्य च विहारस्थानविश्रामसंवेशप्राङ्गणाजिरैः यथोपजोषं रचितैर्विस्मापनमिवात्मनः ईदृग्गृहं तत्पश्यन्तीन्नातिप्रीतेन चेतसा सर्वभूताशयाभिज्ञः प्रावोचत्कर्दमस्वयम् निमज्जास्मिन् हृदे भीरुविमानमिदमारुह इदं शुक्लकृतं तीर्थमाशिषामाप्तये नृणाम् सा तद्भर्तुः समादाय वचः कुवलये क्षणा सरजं बिभ्रती वासो वेणीभूतांश्च मूर्धजान् अङ्गं च मलपङ्केन सञ्छन्नं शबलस्तनम्
आविवेश सरस्वत्याः सरशिवजलाशयम् सान्तः सरसि वेश्मस्थाः शतानि दशकन्यकाः सर्वाः कैशोरवयसो ददर्शोत्पलगन्धयः तान् दृष्ट्वा सहसोत्थाय प्रोचुः प्राञ्जलयस्त्रियः वयं कर्मकरीस्तुभ्यं शाधिनः करवाम किम् स्नानेन तां महार्हेण स्नापयित्वा मनस्विनीम् दुकूले निर्मले नूत्ने ददुरस्यै च मानद भूषणानि परार्घ्यानि वरीयांसि द्युमन्ति च अन्नं सर्वगुणोपेतं पानं चैवामृतासवम् अथादर्शे स्वमात्मानं स्रग्विणं विरजाम्बरम् विरजं कृतस्वस्त्ययनं कन्याभिर्बहुमानितम् दृष्ट्वा कृतशिरस्नानं सर्वाभरणभूषितम् निष्कग्रीवं वलयिनं कूजत्काञ्चननूपुरम् शोण्योरध्यस्तया काञ्च्या काञ्चन्या बहुरत्नया हारेण च महार्हेण रुचकेन च भूषितम् सुभ्रुवा सुदताश्लक्ष्णस्निग्धापाङ्गेन चक्षुषा पद्मकोशस्पृधा नीलैरलकैश्चलसन्मुखम् यदा सस्मारऋषभं ऋषीणां दयितं पतिम् तत्र चास्ते सहस्त्रीभिर्यत्रास्ते सप्रजापतिः भर्तुः पुरस्तादात्मानं स्त्रीसहस्रवृतं तदा निशाम्य तद्योगगतिं संशयं प्रत्यपद्यत सतां कृतमलस्नानां विभ्राजन्तीमपूर्ववत् आत्मनो बिभ्रतीं रूपं संवीतरुचिरस्तनम् विद्याधरी सहस्रेण सेव्यमानां सुवाससम् जातभावो विमानं तदारोहयदमित्रहन् तस्मिन्नलुप्तमहिमा प्रिययानुषक्तो विद्याधरीभिरुपचीर्णवपुर्विमाने बभ्राज उत्कचक उद्गुणपानवीच्यस्ताराभिरावृत इवोडुपतिर्नभस्थः तेनाष्टलोकपविहारकुलाचलेन्द्रद्रोणीष्वनङ्गस्खमारुतसौभगासु सिद्धैर्नुतोद्युधुनिपातशिवस्वनासुरे मे चिरन्धनदवल्ललनावरूथी वैस्रम्भके सुरवने नन्दने पुष्पभद्रके मानसे चैत्ररथ्ये च सरे मे रामया सह भ्राजिष्णुना विमानेन कामगेन महीयसा वैमानिकानत्यशेतचरन् लोकान् यथानिलः किन्दुरापादनन्तेषां पुंसामुद्दामचेतसाम् यैराश्रितस्तीर्थपदश्चरणो व्यसनात्ययः प्रेक्षयित्वा भुवो गोलं पत्न्यै यावान् स्वसंस्थया बह्वाश्चर्यं महायोगी स्वाश्रमायन्यवर्तत विभज्य नवधात्मानं मानवीं सुरतोत्सुकाम् रामान्निरमयन्द्रे मे वर्षपूगान्मुहूर्तवत् तस्मिन् विमान उत्कृष्टां शय्यां रतिकरीं श्रिता न चाबुध्यत तं कालं पत्या वीच्येन सङ्गता एवं योगानुभावेन दम्पत्यो रममाणयोः शतं व्यतीयुः शरदः कामलालसयोर्मनाक् तस्यामाधत्तरेतस्तां भावयन्नात्मनात्मवित् नवधा विधाय रूपं स्वं सत्यसङ्कल्पविद्विभुः ततः सा सुषुवे सद्यो देवहूतिस्त्रियः प्रजाः सर्वास्ताश्चारु सर्वाङ्ग्यो लोहितोत्पलगन्धयः पतिं सा प्रव्रजिष्यन्तं तदा लक्ष्योषती सती स्मयमाना विक्लवेन हृदयेन विदूयता लिखन्त्यधोमुखी भूमिं पदा नखमणिश्रिया उवाच ललितां वाचन्निरुध्याश्रुकलां शनैः सर्वं तद्भगवान् मह्यमुपोवाह प्रतिश्रुतम् अथापि मे प्रपन्नाया अभयं दातुमर्हसि ब्रह्मन् दुहितृभिस्तुभ्यं विमृश्याः पतयः समाः अपि स्यान्मे विशोकाय त्वयि प्रव्रजिते वनम्
एतावतालङ्कालेन व्यतिक्रान्तेन मे प्रभो इन्द्रियार्थप्रसङ्गेन परित्यक्तपरात्मनः इन्द्रियार्थेषु सज्जन्त्या प्रसङ्गस्त्वयि मे कृतः अजानन्त्या परं भावं तथाप्यस्त्वभवाय मे संयोगः संसृतेर्हेतुरसत्सु विहितो धिया स एव साधुषु कृतो निस्सङ्गत्वाय कल्पते नेह यत्कर्मधर्माय न विरागाय कल्पते न तीर्थपदसेवायै जीवन्नपि मृतो हि सः साहं भगवतो नूनं वञ्चिता मायया दृढम् या त्वां विमुक्तिदं प्राप्य न मुमुक्षेह बन्धनात् मैत्रेय उवाच निर्वेदवादिनीमेवं मनोर्दुहितरं मुनिः दयालुः शालिनीमाह शुक्लाभिव्याहृतं स्मरन् ऋषिरुवाच माखिदो राजपुत्रीत्थमात्मानं प्रत्यनिन्दिते भगवांस्तेक्षरो गर्भमदूरात् सम्प्रपत्स्यते धृतव्रतासु भद्रन्ते दमेन नियमेन च तपोद्रविणदानैश्च श्रद्धया चेश्वरं भज सत्वयाराधितः शुक्लो वितन्वन्मामकं यशः छेत्ता ते हृदयग्रन्थिमौदर्यो ब्रह्मभावनः मैत्रेय उवाच देवहूत्यपि सन्देशं गौरवेण प्रजापतेः सम्यक् श्रद्धाय पुरुषं कूटस्थमभजद्गुरुम् तस्यां बहुतिथे काले भगवान् मधुसूदनः कार्दमं वीर्यमापन्नो जज्ञेऽग्निरिव दारुणी अवादयंस्तदा व्योम्निवादित्राणि घना घनाः गायन्ति तं स्म गन्धर्वा नृत्यन्त्यप्सरसो मुदा पेतुः सुमनसो दिव्याः खेचरैरपवर्जिताः प्रसेदुश्च दिशः सर्वा अम्भांसि च मनांसि च तत्कर्दमाश्रमपदं सरस्वत्या परिप्लुतम् स्वयंभूः सार्धमृषिभिर्मरीच्यादिभिरभ्यगात् भगवन्तं परं ब्रह्म सत्त्वेनांशेन शत्रुहन् तत्त्वसङ्ख्यानविज्ञप्त्यै जातं विद्वानजस्वराट् सभाजयन् विशुद्धेन चेतसा तच्चिकीर्षितम् प्रहृष्यमाणैरसुभिः कर्दमञ्चेदमभ्यधात् ब्रह्मोवाच त्वया मे पचितिस्तातकल्पिता निर्व्यलीकतः यन्मे सञ्जगृहे वाक्यं भवान् मानदमानयन् एतावत्येव शुश्रूषा कार्या पितरिपुत्रकैः बाढमित्यनुमन्येत गौरवेण गुरोर्वचः इमा दुहितरः सत्यस्तव वत्ससु मध्यमाः सर्गमेताः प्रभावैः स्वैर्बृंहयिष्यन्ति नैकधा अतस्त्वं ऋषिमुख्येभ्यो यथाशीलं यथा रुचि आत्मजाः परिदेह्यङ्गविस्तृणीहि यशो भुवि वेदाहमाद्यं पुरुषमवतीर्णं स्वमायया भूतानां शेवधिन्देहं बिभ्राणं कपिलं मुनिम् ज्ञानविज्ञानयोगेन कर्मणामुद्धरंश्च यः हिरण्यकेशः पद्माक्षः पद्ममुद्रापदाम्बुजः एष मानविते गर्भं प्रविष्टः कैटभार्दनः अविद्यासंशयग्रन्थिं छित्त्वा गां विचरिष्यति अयं सिद्धगणाधीशः साङ्ख्याचार्यैः सुसम्मतः लोके कपिल इत्याख्यां गन्ता ते कीर्तिवर्धनः मैत्रेय उवाच तावाश्वास्य जगत्स्रष्टा कुमारैः सह नारदः हंसो हंसेन यानेन स्वधाम प्रत्यपद्यत गते शतधृतौ क्षत्तः कर्दमस्तेन चोदितः यथोदितं स्वदुहितॄः प्रादाद्विश्वसृजान्ततः मरीचये कलां प्रादाद् अनसूयाम् अथात्रये श्रद्धामङ्गिरसे यच्छत्पुलस्त्याय हविर्भुवम्
पुलहाय गतिं युक्तां कृतवे च क्रियां सतीं ख्यातिं च भृगवे यच्छद्वसिष्ठायाप्यरुन्धतीम् अथर्वणे ददाच्छान्तिं यया यज्ञो वितन्यते विप्रर्षभान् कृतोद्वाहान् सदारान् समलालयत् ततस्तरुषयः क्षत्तः कृतदारा निमन्त्र्यतम् प्रातिष्ठन्नन्दमापन्नाः स्वं स्वमाश्रममण्डलम् स चावतीर्णन् त्रियुगमाज्ञाय विबुधर्षभम् विविक्त उपसङ्गम्य प्रणम्य समभाषत अहो पापच्यमानानान्निरये स्वैरमङ्गलैः कालेन भूयसा नूनं प्रसीदन्तीह देवताः बहुजन्मविपक्वेन सम्यग्योगसमाधिना द्रष्टुं यतन्ते यतयः शून्यागारेषु यत्पदम् स एव भगवानद्य हेलनन्न गणय्यनः गृहेषु जातो ग्राम्याणां यस्वानां पक्षपोषणः स्वीयं वाक्यमृतं कर्तुमवतीर्णोऽसि मे गृहे चिकीर्षुर्भगवन् शर्म भक्तानामभिवर्धनः तान्येव तेऽभिरूपाणि रूपाणि भगवंस्तव यानि यानीह रोचन्ते स्वजनानामरूपिणः त्वां सूरिभिस्तत्त्वबुभुत्सयाद्धा सदाभिवादार्हणपादपीठम् ऐश्वर्यवैराग्ययशोवबोधवीर्यश्रिया पूर्णमहं प्रपद्ये परं प्रधानं पुरुषं महान्तं कालं कविं त्रिवृतं लोकपालम् आत्मानुभूत्यानुगतप्रपञ्चं स्वच्छन्दशक्तिं कपिलं प्रपद्ये तन्त्वाभिपृच्छेद्य पतिं प्रजानां त्वयावतीर्णेन उताप्तकामः परिव्राजां पदवीमास्थितोऽहं चरिष्ये त्वां हृदि युञ्जन् विशोकः भगवानुवाच मया प्रोक्तं हि लोकस्य प्रमाणं सत्यलौकिके अथाजनिमया तुभ्यं यदवोचमृतं मुने एतन्मे जन्मलोकेऽस्मिन् मुमुक्षूणां दुराशयात् प्रसङ्ख्यानाय तत्त्वानां समत्वायात्मदर्शिनाम् एष आत्मपथो व्यक्तो नष्टः कालेन भूयसा तं प्रवर्तयितुं देहमिमं विद्धि मया भृतम् गच्छ कामं मया पृष्टो मयि सन्न्यस्तकर्मणा जित्वा सुदुर्जयं मृत्युममृतत्वाय मां भज मामात्मानं स्वयं ज्योतिः सर्वभूतगुहाशयम् आत्मन्येवात्मना वीक्ष्य विशोको भयमृच्छसि विश्वमेतद्धि शास्त्रेण विज्ञायात्मानमीश्वरम् मुनिः शान्तमनो वाक्यस्तदा नाख्यात्युपप्लवः मात्राध्यात्मिकीं विद्यां शमनीं सर्वकर्मणां वितरिष्ये यया चासौ भयं चातितरिष्यति मैत्रेय उवाच एवं समुदितस्तेन कपिलेन प्रजापतिः दक्षिणीकृत्य तं प्रीतो वनमेव जगामः व्रतं स आस्थितो मौनमात्मैकशरणो मुनिः निस्सङ्गो व्यचरत्क्षोणीमनग्निरनिकेतनः मनो ब्रह्मणि युञ्जानो यत्तत्सदसतः परम् गुणावभासे विगुण एकभक्त्यानुभाविते निरहङ्कृतिर्निर्ममश्च निर्द्वन्द्वः समदृक् स्वदृक् प्रत्यग्रः शान्तधीर्धीरः प्रशान्तोर्मिरिवो दधिः आत्मानं सर्वभूतेषु भगवन्तमवस्थितम् अपश्यत् सर्वभूतानि भगवत्यपि चात्मनि वासुदेवे भगवति सर्वज्ञे प्रत्यगात्मनि परेण भक्तिभावेन लब्धात्मा मुक्तबन्धनः इच्छाद्वेषविहीनेन सर्वत्र समचेतसा भगवद्भक्तियोगेन प्राप्तो भागवतीं गतिम् राजोवाच कपिलस्तत्त्वसङ्ख्याता भगवानात्ममायया जातः स्वयमजः साक्षादात्मप्रज्ञप्तये नृणाम् अर्हस्य धर्मिणां पुंसां गरिम्णः सर्वयोगिनाम्
विश्रुतौ श्रुतदेवस्य भूरि तृप्यन्ति मे सवः यद्यद्विधत्ते भगवान् स्वच्छन्दात्मात्ममायया तानि मे श्रद्धधानस्य कीर्तन्यान्यनुकीर्तय। शुक उवाच द्वैपायनसखश्चैवं मैत्रेयो भगवांस्तथा प्राहैनं विदुरं प्रीत आन्वीक्षिक्यां प्रचोदितः। मैत्रेय उवाच पितरिप्रस्थितेरण्यं मातुः प्रियचिकीर्षया तस्मिन् बिन्दुसरे वात्सीद् भगवान् कपिलः किल तमासीनमकर्माणं तत्त्वमार्गाग्रदर्शनम् स्वसुतं देवहूत्याह धातुः संस्मरति वचः। देवहूतिरुवाच निर्विण्णातितरां भूमन्न सदिन्द्रियतर्पणात् येन सम्भाव्यमानेन प्रपन्नान्धतमः प्रभो तस्य त्वं तमसोऽन्धस्य दुष्पारस्याद्यपारगम् सच्चक्षुर्जन्मनामन्ते लब्धं मे त्वदनुग्रहात्। याद्यो भगवान् पुंसामीश्वरो वै भवान् किल लोकस्य तमसान्धस्य चक्षुः सूर्य इवोदितः अथ मे देव सम्मोहमपाक्रष्टुं त्वमर्हसि यो वग्रहोऽहं ममेतीत्येतस्मिन् योजितस्त्वया तन्त्वागताहं शरणं शरण्यं स्वभृत्य संसारतरोः कुठारम् जिज्ञासया प्रकृतेः पूरुषस्य नमामि सद्धर्मविदां वरिष्ठम्। मैत्रेय उवाच इति स्वमातुर्निरवद्यमीप्सितं निशम्य पुंसामपवर्गचोदनम् धियाभिनन्द्यात्मवतां सतां गतिर्बभाष ईषत् स्मितशोभिताननः। भगवानुवाच योगाध्यात्मिकः पुंसां मतो निःश्रेयसाय मे अत्यन्तोपरतिर्यत्र दुःखस्य च सुखस्य वै तमिमन्ते प्रवक्ष्यामि यमवोचं पुरा नघे ऋषीणां श्रोतुकामानां योगमुर्वङ्गनैपुणम् चेतः खल्वस्य बन्धाय मुक्तये चात्मनो मतम् गुणेषु सक्तं बन्धाय रतं वा पुंसि मुक्तये अहं ममाभिमानोत्थैः कामलोभादिभिर्मलैः वीतं यदा मनः शुद्धमदुःखमसुखं समम् तदा पुरुष आत्मानं केवलं प्रकृतेः परम् निरन्तरं स्वयं ज्योतिरणिमानमखण्डितम् ज्ञानवैराग्ययुक्तेन भक्तियोगेन चात्मना परिपश्यत्युदासीनां प्रकृतिं च हतौजसम् न युज्यमानया भक्त्या भगवत्यखिलात्मनि सदृशोऽस्ति शिवः पन्था योगिनां ब्रह्मसिद्धये प्रसङ्गमजरं पाशमात्मनः कवयो विदुः स एव साधुषु कृतो मोक्षद्वारमपावृतम् तितिक्षवः कारुणिकाः सुहृदः सर्वदेहिनाम् अजातशत्रवः शान्ताः साधवः साधुभूषणाः मय्यनन्येन भावेन भक्तिं कुर्वन्ति ये दृढाम् मत्कृते त्यक्तकर्माणस्त्यक्तस्वजनबान्धवाः मदाश्रयाः कथामृष्टाः शृण्वन्ति कथयन्ति च तपन्ति विविधां स्तापानैकात्म्यगतचेतसः तयेते साधवः साध्वी सर्वसङ्गविवर्जिताः सङ्गस्तेष्वथते प्रार्थ्यः सङ्गदोषहराहिते प्रसङ्गान् मम वीर्यसम्पदो भवन्ति हृत्कर्णरसायनाः कथाः तज्जोषणादाश्वपवर्गवर्त्मनि श्रद्धावती भक्तिरनुक्रमिष्यति भक्त्या पुमाञ्जातविराग ऐन्द्रियादृष्टश्रुतात्मद्रविणानुचिन्तया चित्तस्य यत्तो ग्रहणे योगयुक्तो यतिष्यते ऋजुभिर्योगमार्गैः असेवयायं प्रकृतेर्गुणानां ज्ञानेन वैराग्यविजृम्भितेन योगेन मय्यर्पितया च भक्त्या मां प्रत्यगात्मानमिहावरुन्धे। देवहूतिरुवाच
कास्वि त्वय्यर्पिता भक्तिः कीदृशी मम गोचरा यया पदन्ते निर्वाणमञ्जसा प्राप्नुयामहम् यो योगो भगवत्प्राप्तौ निर्वाणात्मंस्त्वयोदितः कीदृशः कतिचाङ्गानि यतस्तत्त्वावबोधनम् तदेतं मे विजानीहि यथाहं मन्दधीर्हरे सुखं बुद्ध्येय दुर्बोधं योषा भवदनुग्रहात् मैत्रेय उवाच विदित्वार्थं कपिलो मातुरित्थं जातस्नेहो यत्र तन्वाभिजातः तत्त्वाम्नायं यत्प्रवदन्ति साङ्ख्यं प्रावोचद्वै भक्तिवितानयोगम् भगवानुवाच देवानां गुणलिङ्गानाम् आनुश्राविककर्मणाम् सत्त्वयेवैकमनसो वृत्तिः स्वाभाविकी तु या अनिमित्ता भगवति भक्तिः सिद्धेर्गरीयसी जरयत्याशु या कोशन्निगीर्णमनलो यथा नैकात्म्यतां मे स्पृहयन्ति केचिन्मत्पादसेवाभिरता मदीहाः येऽन्योन्यतो भागवताः प्रसज्य सम्भाजयन्ते मम पौरुषाणि पश्यन्ति मे ते रुचिराण्यम्बसन्तः प्रसन्नवक्त्रारुणलोचनानि रूपाणि दैत्यासु विनाशनानि साकं वाचं स्पृहणीयां वदन्ति तैर्दर्शनीया वयवैरुदारविलासहासेक्षितवामसूक्तैः हृतात्मनो हृतप्राणस्य भक्तिमन्विच्छतो गतिमण्वीं प्रयुञ्जे अथो विभूतिं मम माययाचितामैश्वर्यमष्टाङ्गमनुप्रवृत्तम् श्रियन्न देवीं स्पृहयन्ति भद्रां परस्य मे तेष्णुवते हि लोके न कर्हि चिन्मत्पराः शान्तरूपा नङ्क्षन्ति मे नो निमिषो लेढिहेतिः येषामहं प्रिय आत्मा सुतश्च सखा गुरुः सुहृदो दैवमिष्टम् इमं लोकं तथैवामुमात्मानमुभयायिनम् आत्मानमनुये चेमे ये रायः पशवो गृहाः विसृज्य सर्वानन्याश्च मामेवं विश्वतो मुखम् भजन्त्यनन्यया भक्त्या तान् मृत्योरतिपारये नान्यत्र मद्भगवतः प्रधानपुरुषेश्वरात् आत्मनः सर्वभूतानां भयं तीव्रं निवर्तते मद्भयाद्वातिवातोऽयं सूर्यस्तपति मद्भयात् वर्षतीन्द्रो दहत्यग्निर्मृत्युश्चरति मद्भयात् ज्ञानवैराग्ययुक्तेन भक्तियोगेन योगिनः क्षेमाय पादमूलं मे प्रविशन्त्यकुतो भयम् एतावानेव लोकेऽस्मिन् पुंसान् निःश्रेयसोदयः तीव्रेण भक्तियोगेन मनो मय्यर्पितं स्थितम् भगवानुवाच अथ ते सम्प्रवक्ष्यामि तत्त्वानां लक्षणं पृथक् यद्विदित्वा विमुच्येत पुरुषः प्राकृतैर्गुणैः ज्ञानन्निःश्रेयसार्थाय पुरुषस्यात्मदर्शनम् यदाहुर्वर्णयेतत्ते हृदयग्रन्थिभेदनम् अनादिरात्मा पुरुषो निर्गुणः प्रकृतेः परः प्रत्यग्धामा स्वयं ज्योतिर्विश्वं येन समन्वितम् न जातो न म्रियेतात्मा स हि देहाद्युपाधिभिः निमित्तैरात्ततद्धर्मा यथा स्वप्ने तदीक्षिता स एव प्रकृतिं सूक्ष्मान् देवीं गुणमयीं विभुः यदृच्छयैवोपगतामभ्यपद्यत लीलया गुणैर्विचित्राः सृजतीं सरूपाः प्रकृतिं प्रजाः विलोक्य मुमुहे सद्यः स इह ज्ञानगूहया एवं पराभिध्यानेन कर्तृत्वं प्रकृतेः पुमान् कर्मसु क्रियमाणेषु गुणैरात्मनि मन्यते तदस्य संसृतिर्बन्धः पारतन्त्र्यं च तत्कृतम् भवत्यकर्तुरीशस्य साक्षिणो निर्वृतात्मनः कार्यकारणकर्तृत्वे कारणं प्रकृतिं विदुः भोक्तृत्वे सर्वजीवानां पुरुषं प्रकृतेः परम् देवहूतिरुवाच
प्रकृतेः पुरुषस्यापि लक्षणं पुरुषोत्तम ब्रूहि कारणयोरस्य सदसच्च यदात्मकम्। भगवानुवाच यत्तत्त्रिगुणमव्यक्तं नित्यं सदसदात्मकम् प्रधानं प्रकृतिं प्राहुरविशेषं विशेषवत् पञ्चभिः पञ्चभिर्ब्रह्म चतुर्भिर्दशभिस्तथा एतच्चतुर्विंशतिकं गणं प्राधानिकं विदुः। महाभूतानि पञ्चैव भूरापोऽग्निर्मरुन्नभः तन्मात्राणि च तावन्ति गन्धादीनि मतानि मे। इन्द्रियाणि दश श्रोत्रं त्वग्दृग्रसननासिकम् वाक्करौ चरणौ मेढ्रं पायुर्दशम उच्यते। मनोबुद्धिरहङ्कारश्चित्तमित्यन्तरात्मनः चतुर्धा लक्ष्यते भेदो वृत्त्या लक्षणरूपया। एतावानेव सङ्ख्यातो ब्रह्मणः सगुणस्य हि सन्निवेशो मया प्रोक्तो यः कालः पञ्चविंशकः। प्रभावं पौरुषं प्राहुः कालमेके यतो भयम् अहङ्कारविमूढस्य कर्तुः प्रकृतिमीयुषः। प्रकृतेर्गुणसाम्यस्य निर्विशेषस्य मानवी चेष्टा यतः स भगवान् काल इत्युपलक्षितः। अन्तः पुरुषरूपेण कालरूपेण यो बहिः समन्वेत्येष सत्त्वानां भगवानात्ममायया। दैवात्क्षुभितधर्मिण्यां स्वस्यां योनौ परः पुमान् आधत्तवीर्यं सासूतमहत्तत्त्वं हिरण्मयम्। विश्वमात्मगतं व्यञ्जन्कूटस्थो जगदङ्कुरः स्वतेजसा पिबत्तीव्रमात्मप्रस्वापनं तमः। यत्तत्सत्त्वगुणं स्वच्छं शान्तं भगवतः पदम् यदाहुर्वासुदेवाख्यं चित्तं तन्महदात्मकम्। स्वच्छत्वमविकारित्वं शान्तत्वमिति चेतसः वृत्तिभिर्लक्षणं प्रोक्तं यथापां प्रकृतिः परा। महत्तत्त्वाद्विकुर्वाणाद्भगवद्वीर्यसम्भवात् क्रियाशक्तिरहङ्कारस्त्रिविधः समपद्यत। वैकारिकस्तैजसश्च तामसश्च यतो भवः मनसश्चेन्द्रियाणां च भूतानां महतामपि। वैकारिकोऽधिदैवं तु बुद्धिः प्राणश्च तैजसः तामसस्त्वर्थमात्रं च गुणव्यतिकरस्त्रिवृत्। सहस्रशिरसं साक्षाद्यमनन्तं प्रचक्षते सङ्कर्षणाख्यं पुरुषं भूतेन्द्रियमनोमयम्। कर्तृत्वं करणत्वं च कार्यत्वं चेति लक्षणम् शान्तघोरविमूढत्वमिति वा स्यादहङ्कृतेः। वैकारिकाद्विकुर्वाणान्मनस्तत्त्वमजायत यत्सङ्कल्पविकल्पाभ्यां वर्तते कामसम्भवः। यद्विदुर्ह्यनिरुद्धाख्यं हृषीकाणामधीश्वरम् शारदेन्दीवरश्यामं सम्राध्यं योगिभिः शनैः। तैजसा तु विकुर्वाणाद्बुद्धितत्त्वमभूत्सति द्रव्यस्फुरणविज्ञानमिन्द्रियाणामनुग्रहात्। संशयोऽथ विपर्यासो निश्चयः स्मृतिरेव च स्वाप इत्युच्यते बुद्धेर्लक्षणं वृत्तिभिः पृथक्। तैजसानीन्द्रियाण्येव क्रियाज्ञानविभागशः प्राणस्य च क्रियाशक्तिर्बुद्धेर्विज्ञानशक्तिता। तामसाच्च विकुर्वाणाद्भगवद्वीर्यचोदितात् शब्दमात्रमभूत्तस्मान्नभः श्रोत्रं तु शब्दगम्। अर्थाश्रयत्वं शब्दस्य द्रष्टुर्लिङ्गत्वमेव च तन्मात्रत्वं च नभसो लक्षणं कवयो विदुः। भूतानां छिद्रदातृत्वं बहिरन्तरमेव च प्राणेन्द्रियात्मधिष्ण्यत्वं नभसो वृत्तिलक्षणम्। नभसः शब्दतन्मात्रात् कालगत्या विकुर्वतः स्पर्शो भवत्ततो वायुस्त्वक्स्पर्शस्य च सङ्ग्रहः। मृदुत्वं कठिनत्वं च शैत्यमुष्णत्वमेव च
एतत्स्पर्शस्य स्पर्शत्वं तन्मात्रत्वं नभस्वतः चालनं व्यूहनं प्राप्तिर्नेतृत्वं द्रव्यशब्दयोः सर्वेन्द्रियाणामात्मत्वं वायोः कर्माभिलक्षणम् वायोश्च स्पर्शतन्मात्राद्रूपं दैवेरितादभूत् समुत्थितं ततस्तेजश्चक्षुरूपोपलम्भनम् द्रव्याकृतित्वं गुणता व्यक्तिसंस्थात्वमेव च तेजस्त्वं तेजसः साध्विरूपमात्रस्य वृत्तयः द्योतनं पचनं पानमदनं हिममर्दनम् तेजसो वृत्तयस्त्वेताः शोषणं क्षुत्रुडुद्भवः रूपमात्राद्विकुर्वाणात्तेजसो दैव चोदितात् रसमात्रमभूत्तस्मादम्भो जिह्वा रसग्रहः कषायो मधुरस्तिक्तः कट्वाम्ल इति नैकधा भौतिकानां विकारेण रस एको विभिद्यते क्लेदनं पिण्डनं तृप्तिः प्राणनाप्यायनोन्दनम् तापापनोदो भूयस्त्वमम्भसो वृत्तयस्त्विमाः रसमात्राद्विकुर्वाणादम्भसो दैव चोदितात् गन्धमात्रमभूत्तस्मात् पृथ्वीघ्राणस्तु गन्धगः करम्भपूतिसौरभ्यशान्तोग्राम्लादिभिः पृथक् द्रव्यावयववैषम्याद्गन्ध एको विभिद्यते भावनं ब्रह्मणस्थानं धारणं सद्विशेषणम् सर्वसत्त्वगुणोद्भेदः पृथिवी वृत्तिलक्षणम् नभो गुणविशेषोऽर्थो यस्य तच्छ्रोत्रमुच्यते वायोर्गुणविशेषोऽर्थो यस्य तत्स्पर्शनं विदुः तेजो गुणविशेषोऽर्थो यस्य तच्चक्षुरुच्यते अम्भो गुणविशेषोऽर्थो यस्य तद्रसनं विदुः भूमेर्गुणविशेषोऽर्थो यस्य सघ्राण उच्यते परस्य दृश्यते धर्मो ह्यपरस्मिन् समन्वयात् अतो विशेषो भावानां भूमावेवोपलक्ष्यते एतान्यसंहत्य यदा महदादीनि सप्त वै न शेकुः पुरुषं स्रष्टुं भोगायतनमञ्जसा कालकर्मगुणोपेतो जगदादिरुपाविशत् ततस्तेनानुविद्धेभ्यस्तत्त्वेभ्योऽण्डमचेतनम् उत्थितं पुरुषो यस्मादुदतिष्ठदसौ विराट् एतदण्डं विशेषाख्यं क्रमवृद्धैर्दशोत्तरैः तोयादिभिः परिवृतं प्रधानेनावृतं बहिः यत्र लोकवितानोऽयं रूपं भगवतो हरेः हिरण्मयादाण्डकोशादुत्थाय सलिलेशयात् समाविश्य महादेवो बहुधा निर्बिभेदखम् निरभिद्यतास्य प्रथमं मुखं वाणी ततोऽभवत् वाण्यावह्निरथो नासे घ्राणोतः प्राणयेतयोः प्राणाद्वायुरभिद्येतामक्षिणी चक्षुरेतयोः तस्मात् सूर्योऽन्वभिद्येतां कर्णौ श्रोत्रं ततो दिशः निर्बिभेदविराजस्त्वग्रोमश्मश्रवादयस्ततः ततश्चौषधयः पश्चाच्छिष्णन् निर्बिभिदे ततः रेतस्तस्मादाप आसन्निरभिद्यत वै गुदम् गुदादपानोपानाच्च मृत्युर्लोकभयङ्करः हस्तौ च निरभिद्येतां बलन्ताभ्यां ततः स्वराट् पादौ च निरभिद्येतां गतिस्ताभ्यां ततो हरिः नाड्यश्च निरभिद्यन्तताभ्यो लोहितमाहृतम् नद्यस्ततः समभवन्नुदरन्निरभिद्यत क्षुत्पिपासे ततस्यातां समुद्रस्तुतयोरभूत् अथास्य हृदयं भिन्नं हृदयान्मन उत्थितम् मनसश्चन्द्रमा जातो बुद्धिर्बुद्धेर्गिरां पतिः अहङ्कारस्ततो रुद्रश्चित्तं चैत्यस्ततोऽभवत् एते ह्यभ्युत्थिता देवा नैवास्योत्थापने शकन् पुनराविविशुक्खानि तमुत्थापयितुं क्रमात्
वह्निर्वाचा मुखं भेजे नोदतिष्ठत्ततो विराट् घ्राणेन नासिकां वायुः नोदतिष्ठत्ततो विराट् अक्षिणी चक्षुषादित्यो नोदतिष्ठत्ततो विराट् श्रोत्रेण कर्णौ च दिशो नोदतिष्ठत्ततो विराट् त्वचं रोमभिरोषध्यो नोदतिष्ठत्ततो विराट् रेतसा शिष्णमापस्तु नोदतिष्ठत्ततो विराट् गुदं मृत्युरपानेन नोदतिष्ठत्ततो विराट् हस्ताविन्द्रो बलेनैव नोदतिष्ठत्ततो विराट् विष्णुर्गत्यैव चरणौ नोदतिष्ठत्ततो विराट् नाडीर्नद्यो लोहितेन नोदतिष्ठत्ततो विराट् क्षुत्रुभ्यामुदरं सिन्धुर्नोदतिष्ठत्ततो विराट् हृदयं मनसा चन्द्रो नोदतिष्ठत्ततो विराट् बुद्ध्या ब्रह्मापि हृदयं नोदतिष्ठत्ततो विराट् रुद्रोऽभिमत्या हृदयं नोदतिष्ठत्ततो विराट् चित्तेन हृदयं चैत्यः क्षेत्रज्ञः प्राविशद्यदा विराट् तदैव पुरुषः सलिलादुदतिष्ठत यथा प्रसुप्तं पुरुषं प्राणेन्द्रियमनोधियः प्रभवन्ति विना येन नोत्थापयितुमोजसा तमस्मिन् प्रत्यगात्मानं धिया योगविपक्वया भक्त्या विरक्त्या ज्ञानेन विविच्यात्मनि चिन्तयेत् प्रकृतिस्थोऽपि पुरुषो नाज्यते प्राकृतैर्गुणैः अविकारादकर्तृत्वान्निर्गुणत्वाज्जलार्कवत् स एष यर्हि प्रकृतेर्गुणेष्वभिविषज्यते अहङ्कारविमूढात्मा कर्तास्मीत्यभिमन्यते तेन संसारपदवीम् अवशोभ्येत्य निर्वृतः प्रासङ्गिकैः कर्मदोषैः सदसन्मिश्रयोनिषु अर्थे ह्यविद्यमानेऽपि संसृतिर्न निवर्तते ध्यायतो विषयानस्य स्वप्नेनर्थागमो यथा प्रबुध्यस्वप्नसुप्तिभ्यां संस्मरन्नात्मवैशसम् वैतथ्यं व्यभिचारं च नासौ ध्यायेद्यतो भयम् अत एव शनैश्चित्तं प्रसक्तमसतां पथि भक्तियोगेन तीव्रेण विरक्त्यात्मवशन्नयेत् यमादिभिर्योगपथैरभ्यसन् श्रद्धयान्वितः मयि भावेन सत्येन मत्कथाश्रवणेन च सर्वभूतसमत्वेन निर्वैरेणाप्रसङ्गतः ब्रह्मचर्येण मौनेन स्वधर्मेण महीयसा यदृच्छयोपलब्धेन सन्तुष्टो मितभुङ्मुनिः विविक्तशरणः शान्तो मैत्रः करुण आत्मवान् सानुबन्धे च देहेऽस्मिन्न कुर्वन्न सदाग्रहम् ज्ञानेन दृष्टतत्त्वेन प्रकृतेः पुरुषस्य च निवृत्तबुद्ध्यवस्थानो दूरीभूतान्यदर्शनः उपलभ्यात्मनात्मानं चक्षुषेवार्कमेकदृक् मुक्तलिङ्गः सदा भासमसति प्रतिपद्यते सतो बन्धुं समं चक्षुः सर्वानुस्यूतमद्वयम् यथा जलस्थ आभासस्थलस्थेनाभिदृश्यते स्वाभासेन यथा सूर्यो जलस्थेन दिवि स्थितः एवं त्रिवृदहङ्कारो भूतेन्द्रियमनोगुणैः स्वाभासैर्लक्षितोऽनेन सदा भासेन सत्यदृक् भूतसूक्ष्मेन्द्रियमनो बुद्ध्यादिष्विह निद्रया लीनेषु सत्सु यस्तत्र विनिद्रो निरहङ्क्रियः मन्यमानस्तदात्मानमनष्टो नष्टवन्मृषा नष्टेऽहङ्करणे द्रष्टा नष्टचित्त इवातुरः एवं प्रत्यवमृष्यासावात्मानं प्रतिपद्यते साहङ्कारस्य द्रव्यस्य योऽवस्थानमनुग्रहः देवहूतिरुवाच पुरुषं प्रकृतिर्ब्रह्मन्न विमुञ्चति कर्हिचित् अन्योन्यापाश्रयत्वाच्च नित्यत्वादनयोः प्रभो यथा गन्धस्य भूमेश्च न भावो व्यतिरेकतः
अपां रसस्य च यथा तथा बुद्धेः परस्य च अकर्तुः कर्मबन्धोऽयं पुरुषस्य यदाश्रयः गुणेषु सत्सु प्रकृतेः कैवल्यन्तेष्वतः कथम् सकृत्तत्वावमर्शेन निवृत्तं भयमुल्बणम् निवृत्तस्यानिवृत्तत्वात् पुनः प्रत्यवतिष्ठते। भगवानुवाच अनिमित्तप्रवृत्तेन स्वधर्मेणामलत्मना तीव्रया मयि भक्त्या च श्रुतिसम्भृतया चिरम् दृष्टतत्त्वेन ज्ञानेन वैराग्येण बलीयसा तपोयुक्तेन योगेन तीव्रेणात्मसमाधिना प्रकृतिः पुरुषस्यैवं दह्यमाना त्वहर्निशम् तिरोभवित्री शनकैरग्नेर्योनिरिवारणिः भुक्तभोगा परित्यक्ता दृष्टदोषा च नित्यशः नेश्वरस्याशुभं धत्ते स्वे महिं निस्थितस्य च यथा ह्यप्रतिबुद्धस्य प्रस्वापो बह्वनर्थकृत् स एव प्रतिबुद्धस्य न वै मोहाय कल्पते। एवं विदिततत्त्वस्य प्रकृतिर्मयि मानसम् युञ्जतो नापकुरुते आत्मा रामस्य कर्हिचित् यदैवमध्यात्मरतः कालेन बहुजन्मना सर्वत्र जातवैराग्य आब्रह्मभुवनान्मुनिः मद्भक्तः प्रतिबुद्धार्थो मत्प्रसादेन भूयसा निःश्रेयसं स्वसंस्थानं कैवल्याख्यं मदाश्रयम् प्राप्नोति हाञ्जसा धीरः स्वदृशाच्छिन्नसंशयः यद्गत्वा न निवर्तेत योगी लिङ्गविनिर्गमे यदा न योगोपचितासु चेतो मायासु सिद्धस्य विषज्यतेऽम्ब अनन्यहेतुष्वथ मे गतिः स्याद् आत्यन्तिकी यत्र न मृत्युहासः। भगवानुवाच योगस्य लक्षणं वक्ष्ये सबीजस्य नृपात्मजे मनो येनैव विधिना प्रसन्नं याति सत्पथम् स्वधर्माचरणं शक्त्या विधर्माच्च निवर्तनम् दैवलब्धेन सन्तोष आत्मविच्चरणार्चनम् ग्राम्यधर्मनिवृत्तिश्च मोक्षधर्मरतिस्तथा मितमेध्यादनं शश्वद्विविक्तक्षेत्रसेवनम् अहिंसा सत्यमस्तेयं यावदर्थपरिग्रहः ब्रह्मचर्यं तपःशौचं स्वाध्यायः पुरुषार्चनम् मौनं सदासनं स्थैर्यं प्राणानां च जयः शनैः प्रत्याहारश्चेन्द्रियाणां विषयान् मनसा हृदि स्वधिष्ण्यानामेकदेशे मनसा प्राणधारणम् वैकुण्ठलीलाभिध्यानं समाधानं तथात्मनः एतैरन्यैश्च पथिभिर्मनो दुष्टमसत्पथम् बुद्ध्या युञ्जीत शनकैर्जितप्राणो ह्यतन्द्रितः शुचौ देशे प्रतिष्ठाप्य विजितासन आसनम् तस्मिन् स्वस्ति समासीन ऋजुकायः समभ्यसेद् प्राणस्य शोधयेन्मार्गं पूरकुम्भकरेचकैः प्रतिकूलेन वा चित्तं यथा स्थिरमचञ्चलम् मनोचिरात् स्याद्विरजञ्जितश्वासस्य योगिनः वाय्वग्निभ्यां यथा लोहन् ध्मातं त्यजति वैमलम् प्राणायामैर्दहेद्दोषान् धारणाभिश्च किल्बिषान् प्रत्याहारेण संसर्गान् ध्यानेनानीश्वरान् गुणान् यदा मनस्वं विरजं योगेन सुसमाहितम् काष्ठां भगवतो ध्यायेत् स्वनासाग्रावलोकनः प्रसन्नवदनां भोजं पद्मगर्भारुणेक्षणम् नीलोत्पलदलश्यामं शङ्खचक्रगदाधरम् लसत्पङ्कजकिञ्जल्कपीतकौशेयवाससम् श्रीवत्सवक्षसं भ्राजत्कौस्तुभामुक्तकन्धरम् मत्तद्विरेफाकुलया परीतं वनमालया परार्घ्यहारवलयकिरीटाङ्गदनूपुरम्
काञ्चीगुणोल्लसच्छ्रोणिं हृदयाम्भोजविष्टरम् दर्शनीयतमं शान्तं मनोनयनवर्धनम् आपीच्य दर्शनं शश्वत्सर्वलोकनमस्कृतम् सन्तं वयसि कैशोरे भक्तानुग्रहकातरम् कीर्तन्यतीर्थयशसं पुण्यश्लोकयशस्करम् ध्यायेद्देवं समग्राङ्गं यावन्नच्यवते मनः स्थितं व्रजन्तमासीनं शयानं वा गुहाशयम् प्रेक्षणीये हितं ध्यायेच्छुद्धभावेन चेतसा तस्मिन् लब्धपदं चित्तं सर्वावयवसंस्थितम् विलोक्यैकत्र संयुज्यादङ्गे भगवतो मुनिः सञ्चिन्तयेद्भगवतश्चरणारविन्दं वज्राङ्कुशध्वजसरोरुहलाञ्छनाढ्यम् उत्तुङ्गरक्तविलसन्नखचक्रवालज्योत्स्नाभिराहतमहद्धृदयान्धकारम् यच्छौचनिःसृतसरित्प्रवरोदकेन तीर्थेन मूर्ध्न्यधिधृतेन शिवः शिवोऽभूत् ध्यातुर्मनःशमलशैलनिसृष्टवध्रं ध्यायेच्चिरं भगवतश्चरणारविन्दम् उरुसुपर्णभुजयोरधिशोभमानावोजो निधी स्वतसिका कुसुमावभासौ व्यालम्बिपीतवरवाससि वर्तमानकाञ्चीकलापपरिरम्भिनितम्बमम्ब नाभिह्रदं भुवनकोशगुहोदरस्थं यत्रात्मयोनिधिषणाखिललोकपद्मम् व्यूढं हरिन्मणिमुषस्तनयोरमुष्यध्यायेद्वयं विततहारमयूखगौरम् वक्षोधिवासमृषभस्य महाविभूतेः पुंसां मनोनयननिर्वृतिमादधानम् कण्ठं च कौस्तुभमणेरधिभूषणार्थं कुर्यान्मनस्यखिललोकनमस्कृतस्य बाहूंश्च मन्दरगिरेः परिवर्तनेन निर्णिक्तबाहुवलयानधिलोकपालान् सञ्चिन्तयेद्दशशतारमसह्यतेजः शङ्खं च तत्करसरोरुहराजहंसम् कौमोदकीं भगवतोदयितां स्मरेतदिग्धामरातिभटशोणितकर्दमेन मालां मधुव्रतवरूथगिरोपघुष्टां चैत्यस्य तत्त्वममलं मणिमस्य कण्ठे भृत्यानुकम्पितधियेह गृहीतमूर्तेः सञ्चिन्तयेद्भगवतो वदनारविन्दम् यद्विस्फुरन्मकरकुण्डलवल्गितेन विद्योतितामलकपोलमुदारहासम् यच्छ्रीनिकेतमलिभिः परिसेव्यमानं भूत्या स्वया कुटिलकुन्तलवृन्दजुष्टम् मीनद्वयश्रियमधिक्षिपदब्जनेत्रं ध्यायेन्मनोमयमतन्त्रित उल्लसद्भ्रू तस्यावलोकमधिकं कृपयाति घोरतापत्रयोपशमनाय निसृष्टमक्ष्णोः स्निग्धस्मितानुगुणितं विपुलप्रसादं ध्यायेच्चिरं विततभावनया गुहायाम् हासं हरेरवनताखिललोकतीव्रशोकाश्रुसागरविशोषणमत्युदारम् सम्मोहनाय रचितं निजमाययास्य भ्रूमण्डलं मनुसुते मकरध्वजस्य ध्यानायनं रहसि तद्बहुलाधरोष्ठभासारुणायिततनुद्विजकुन्दपङ्क्ति ध्यायेत् स्वहृत्कुहरके वसितस्य विष्णोर्भक्त्याद्रयार्पितमना न पृथग् दिदृक्षेत् एवं हरौ भगवति प्रतिलब्धभावो भक्त्याद्रवद्धृदय उत्पुलकप्रमोदः औत्कण्ठ्यबाष्पकलया मुहुरर्द्यमानस्तच्चापि चित्तबडिशं शनकैर्वियुक्ते मुक्ताश्रयं यर्हि निर्विषयं स्वचित्तं निर्वाणमृच्छति मनः सहसा यथार्चिः आत्मानमत्र पुरुषो व्यवधानमेकमन्वीक्षते प्रतिनिवृत्तगुणप्रवाहः सोऽप्येतया चरमया मनसो निवृत्त्या तस्मिन्महिन्नयवसितः सुखदुःखबाह्ये हेतुत्वमप्यसति कर्तरि दुःखयोर्न स्वात्मन्विधत्त उपलब्धपरात्मकाष्ठः देहं तु तन्न चरमं स्थितमुज्झितं वा सिद्धो विपश्यति यतोऽध्यगमत्स्वरूपम् दैवादुपेतमथ दैववशादपेतं वासो यथा परिकृतं मदिरामदान्धः
देहोऽपि दैववशगः खलु कर्म यावत् स्वारम्भकं प्रतिसमीक्षत एव सासुः तं सप्रपञ्चमधिरूढसमाधियोगस्वाप्नं पुनर्न भजते प्रतिबुद्धवत्सः यथा पुत्राच्च वित्ताच्च पृथं मर्त्यः प्रतीयते अप्यात्मत्वेनाभिमताद्देहादेः पुरुषस्तथा यथोल्मुकाद्विस्फुलिङ्गाद्धूमाद्वापि स्वसम्भवात् अप्यात्मत्वेनाभिमताद्दाहकोऽग्निः पृथं मतः भूतेन्द्रियान्तःकरणात् प्रधानाज्जीवसंज्ञितात् आत्मा तथा पृथक् द्रष्टा भगवान् ब्रह्मसंज्ञितः सर्वभूतेषु चात्मानं सर्वभूतानि चात्मनि ईक्षेतानन्यभावेन भूतेषु च तदात्मताम् स्वयोनिषु यथा ज्योतिरेकन्नाना प्रतीयते योनीनां गुणवैषम्यात् तथात्मा प्रकृतौ स्थितः तस्मादिमां स्वां प्रकृतिं देवीं सदसदात्मिकाम् दुर्विभाव्यां पराभाव्यस्वरूपेणावतिष्ठते अन्वयव्यतिरेकाच्च साक्ष्यात्मा व्यभिचारिणः वैतथ्यं व्यभिचारञ्च निद्रान्ते स्यानुचिन्तयेत् देवहूतिरुवाच लक्षणं महदादीनां प्रकृतेः पुरुषस्य च स्वरूपं लक्ष्यते मीशां येन तत्पारमार्थिकम् यथा सांख्येषु कथितं यन्मूलं तत्प्रचक्षते भक्तियोगस्य मे मार्गं ब्रूहि विस्तरशः प्रभो विरागो येन पुरुषो भगवन् सर्वतो भवेत् आचक्ष्वजीवलोकस्य विविधाः कर्मसंसृतीः कालस्येश्वररूपस्य परेषाञ्च परस्य ते स्वरूपं बत कुर्वन्ति यद्धेतोः कुशलं जनाः लोकस्य मिथ्याभिमतेरचक्षुषश्चिरं प्रसुप्तस्य तमस्य नाश्रये श्रान्तस्य कर्मस्वनुविद्धया धिया त्वमाविरासीः किल योगभास्करः मैत्रेय उवाच इति मातुर्वचश्लक्ष्णं प्रतिनन्द्य महामुनिः आबभाषे कुरुश्रेष्ठप्रीतस्तां करुणार्दितः भगवानुवाच भक्तियोगो बहुविधो मार्गैर्भामिनि भाव्यते स्वभावगुणमार्गेण पुंसां भावो विभिद्यते अभिसन्धाय यो हिंसां दम्भं मात्सर्यमेव च संरम्भी भिन्नदृग्भावं मयि कुर्यात् स तामसः विषयानभिसन्धाय यश ऐश्वर्यमेव च अर्चादावर्चयेद्यो मां पृथग्भावः स राजसः कर्मनिर्हारमुद्दिश्य परस्मिन् वा तदर्पणम् यजेद्यष्टव्यमिति वा पृथग्भावः स सात्विकः मद्गुणश्रुतमात्रेण मयि सर्वगुणाश्रये मनोगतिरविच्छिन्ना यथा गङ्गाम्भसोऽम्बुधौ लक्षणं भक्तियोगस्य निर्गुणस्य ह्युदाहृतम् अहैतुक्यव्यवहिता या भक्तिः पुरुषोत्तमे सालोक्यसारष्टिसामीप्यसारूप्यैकत्वमित्युत दीयमानान्न गृह्णन्ति विना मत्सेवनं जनाः स एव भक्तियोगाख्य आत्यन्तिक उदाहृतः येनातिव्रज्य त्रिगुणान् मद्भावायोपपद्यते निषेवितेनानिमित्तेन स्वधर्मेण महीयसा क्रियायोगेन शस्तेन नातिहिंस्रेण नित्यशः मद्धिष्ण्यदर्शनस्पर्शपूजास्तुत्यभिवन्दनैः भूतेषु मद्भावनया सत्येनासङ्गमेन च महतां बहुमानेन हीनानामनुकम्पया मैत्र्या वाचात्मतुल्येषु यमेन नियमेन च आध्यात्मिकानुश्रवणान्नाम संकीर्तनाच्च मे आर्जवेनार्यसङ्गेन निरहङ्क्रियया तथा मद्धर्मेणापि यर्ह्येतैः परिसंशुद्ध आशयः पुरुषस्याञ्जसाभ्येति श्रुतमात्रगुणं हि माम्
यथा वातरथो घ्राणमावृङ्क्ते गन्ध आशयात् एवं योगरतञ्चेत आत्मानमविकार्यत् अहं सर्वेषु भूतेषु भूतात्मावस्थितः सदा तमवज्ञाय मां मर्त्यः कुरुतेर्चाविडम्बनम् यो मां सर्वेषु भूतेषु सन्तमात्मानमीश्वरम् हित्वार्चां भजते मौढ्याद्भस्मन्येव जुहोति सः द्विषतः परकाये मां मानिनो भिन्नदर्शिनः भूतेषु बद्धवैरस्य न मनःशान्तिमृच्छति अहमुच्चावचैर्द्रव्यैः क्रिययोत्पन्नया नघे नैव तृप्येऽर्चितोऽर्चायां भूतग्रामावमानिनः अर्चादावर्चयेत्तावदीश्वरं मां स्वकर्मकृत् यावन्न वेदस्वहृदि सर्वभूतेष्वस्थितम् आत्मनश्च परस्यापि यः करोत्यन्तरोदरम् तस्य भिन्नदृशो मृत्युर्विधत्ते भयमुल्बणम् अथ मां सर्वभूतेषु भूतात्मानं कृतालयम् अर्हयेद्दानमानाभ्यां मैत्र्या भिन्नेन चक्षुषा जीवाः श्रेष्ठा ह्यजीवानां ततः प्राणभृतः शुभे ततः सचित्ताः प्रवरास्ततश्चेन्द्रियवृत्तयः अत्रापि स्पर्शवेदिभ्यः प्रवरा रसवेदिनः तेभ्यो गन्धविदः श्रेष्ठास्ततः शब्दविदो वराः रूपभेदविदस्तत्र ततश्चोभयतो दतः तेषां बहुपदः श्रेष्ठाश्चतुष्पादस्ततो द्विपात् ततो वर्णाश्च चत्वारस्तेषां ब्राह्मण उत्तमः ब्राह्मणेष्वपि वेदज्ञो ह्यर्थज्ञोऽभ्यधिकस्ततः अर्थज्ञात् संशयच्छेत्ता ततः श्रेयान् स्वधर्मकृत् मुक्तसङ्गस्ततो भूयान्न दोग्धा धर्ममात्मनः तस्मान्मय्यर्पिताशेषक्रियार्थात्मरतिर्नरः मय्यर्पितात्मनः पुंसो मयि सन्न्यस्तकर्मणः न पश्यामि परं भूतमकर्तुः समदर्शनात् मनसैतानि भूतानि प्रणमेद्बहुमानयन् ईश्वरो जीवकलया प्रविष्टो भगवानिति भक्तियोगश्च योगश्च मया मानव्युदीरितः ययोरेकतरेणैव पुरुषः पुरुषं व्रजेत् यत्तद्भगवतो रूपं ब्रह्मणः परमात्मनः परं प्रधानात् पुरुषाद्दैवं कर्म विचेष्टितम् रूपभेदास्पदं दिव्यं काल इत्यभिधीयते भूतानां महदादीनां यतो भिन्नदृशां भयम् योऽन्तः प्रविश्य भूतानि भूतैरत्यखिलाश्रयः स विष्णुवाख्यो धिया ज्ञेयः कालः कलयतां प्रभुः न चास्य कश्चिद्दयितो न द्वेष्यो न च बान्धवः आविशत्यप्रमत्तोऽसौ प्रमत्तं जनमन्तकृत् यद्भयाद्वातिवातोऽयं सूर्यस्तपति यद्भयात् यद्भयाद्वर्षते देवो भगणो भाति यद्भयात् यद्वनस्पतयो भीता लताश्चौषधिभिः सह स्वे स्वे कालेऽभिगृह्णन्ति पुष्पाणि च फलानि च स्रवन्ति सरितो भीतानोत्सर्पत्युदधिर्यतः अग्निरिन्धे सगिरिभिर्भूर्न मज्जति यद्भयात् नभो ददाति श्वसतां मार्गं यन्नियमाददः लोकस्य देहं तनुते महान् सप्तभिरावृतः गुणाभिमानिनो देवाः सर्गादिष्वस्य यद्भयात् वर्तन्ते नुयुगं येषां वश एतच्चराचरम् सोऽनन्तोऽन्तकरः कालो नादिरादिकृदव्ययः जनञ्जनेन जनयन्मारयन् मृत्युनात्मनः भगवानुवाच तस्यैतस्य जनो नूनन्नायं वेदोरुविक्रमम् काल्यमानोऽपि बलिना वायोरिव घनावलिः यं यमर्थमुपादत्ते दुःखेन सुखहेतवे
तन्तन्धुनोति भगवान् पुमाञ्छोचति यत्कृते यदध्रुवस्य देहस्य सानुबन्धस्य दुर्मतिः ध्रुवाणि मन्यते मोहाद् गृहक्षेत्रवसूनि च जन्तुर्वै भव एतस्मिन् यां यां योनिमुपव्रजेत् तस्यां स लभते निर्वृतिन्न विरज्यते नरकस्थोऽपि देहं वै न पुमांस्त्यक्तुमिच्छति नारक्यान्निर्वृतौ सत्यान् देवमाया विमोहितः आत्मजाया सुतागारपशुद्रविणबन्धुषु निरूढमूलहृदय आत्मानं बहुमन्यते सन्दह्यमान सर्वाङ्ग एषामुद्वहनादिना करोत्यविरतं मूढो दुरितानि दुराशयः आक्षिप्तात्मेन्द्रियस्त्रीणामसतीनां च मायया रहोरचितसल्लापैः शिशूणां कलभाषणैः गृहेषु कूटधर्मेषु दुःखतन्त्रेष्वतन्द्रितः कुर्वन् दुःखप्रतीकारं सुखवन्मन्यते गृही अर्थैरापादितैर्गुर्व्या हिंसयेतस्ततश्च तान् पुष्णाति येषां पोषेण शेषभुग्यात्यधः स्वयम् वार्तायां लुप्यमानायामारब्धायां पुनः पुनः लोभाभिभूतो निस्सत्त्वः परार्थे कुरुते स्पृहाम् कुटुम्बभरणाकल्पो मन्दभाग्यो वृथोद्यमः श्रियाविहीनः कृपणोऽध्यायञ्छ्वसति मूढधीः एवं स्वभरणाकल्पं तत्कलत्रादयस्तदा नाद्रियन्ते यथा पूर्वं कीनाश इव गोचरम् तत्राप्यजातनिर्वेदो भ्रियमाणः स्वयं भृतैः जरयोपात्तवैरूप्यो मरणाभिमुखो गृहे आस्तेवमत्योपन्यस्तं गृहपाल इवाहरन् आमयेनाप्रदीप्ताग्निरल्पाहारोऽल्पचेष्टितः वायुनोत्क्रमतोत्तारकफसंरुद्धनासिकः खासश्वासकृतायासः कण्ठो घुरुघुरायते शयानः परिशोचद्भिः परिवीतः स्वबन्धुभिः वाच्यमानोऽपि न ब्रूते कालपाशवशं गतः एवं कुटुम्बभरणे व्यापृतात्मा जितेन्द्रियः म्रियते रुदतां स्वानामुरुवेदनयास्तधीः यमदूतौ तदा प्राप्तौ भीमौ सरभसे क्षणौ स दृष्ट्वा त्रस्तहृदयः शकृन्मूत्रं विमुञ्चति यातनादेह आवृत्य पाशैर्बद्ध्वा गले बलात् नीयते दीर्घमध्वानन्दण्ड्यं राजभटा यथा तयोर्निर्भिन्नहृदयस्तर्जनैर्जातवेपथुः पथिष्वभिर्भक्ष्यमाण आर्तोघं स्वमनुस्मरन् शुतृट्परीतोर्कदवानलानिलैः सन्तप्यमानः पथितप्तवालुके कृच्छ्रेण पृष्ठे कषया च ताडितश्चलत्यशक्तोऽपि निराश्रयोदके तत्र तत्र पतञ्छ्रान्तो मूर्छितः पुनरुत्थितः तथा पापीयसा नीतस्तमसा यमसादनम् योजनानां सहस्राणि नवतिर्नवचाध्वनः त्रिभिर्मुहूर्तैर्द्वाभ्यां वा नीतः प्राप्नोति यातनाम् आदीपनं स्वगात्राणां वेष्टयित्वोल्मुकादिभिः आत्ममां सादनं क्वापि स्वकृतं परतोऽपि वा जीवतश्चान्त्राभ्युद्धारश्वगृध्रैर्यमसादने सर्पवृश्चिकदंशाद्यैः स्मरद्भिश्चात्मवैशसम् कृन्तनं चावयवशो गजादिभ्योऽभिदापनम् पातनं गिरिशृङ्गेभ्यो रोधनं चाम्बुगर्तयोः यास्तामिस्रान्धतामिस्ररौरवाद्याश्च यातनाः भुङ्क्ते नरो वा नारी वा मिथः सङ्गेन निर्मिताः अत्रैव नरकस्वर्ग इति मातः प्रचक्षते या यातना वै नारक्यस्ता इहाप्युपलक्षिताः एवं कुटुम्बं बिभ्राण उदरं भर एव च
विसृज्येहो भयं प्रेत्य भुङ्क्ते तत्फलमीदृशम् एकः प्रपद्यते ध्वानं हित्वेह स्वकलेवरम् कुशलेतरपाथेयो भूतद्रोहेण यद्भृतम् दैवेनासादितं तस्य शमलं निरये पुमान् भुङ्क्ते कुटुम्बपोषस्य हृतचित्त इवातुरः केवलेन ह्यधर्मेण कुटुम्बभरणोत्सुकः याति जीवोन्धतामिस्रं चरमन्तमसः पदम् अधस्तान्नरलोकस्य यावतीर्यातनास्तुताः क्रमशः समनुक्रम्य पुनरत्राव्रजेच्छुचिः। भगवानुवाच कर्मणा दैवतन्त्रेण जन्तुर्देहोपपत्तये स्त्रियः प्रविष्ट उदरं पुंसोरेतः कणाश्रयः कलिलन्त्वेकरात्रेण पञ्चरात्रेण बुद्बुदम् दशाहेन तु कर्कन्धुः पेष्यण्डं वा ततः परम् मासेन तु शिरोद्वाभ्यां बाह्वङ्घ्र्याद्यङ्गविग्रहः न खलो मास्थिचर्माणि लिङ्गच्छिद्रोद्भवस्त्रिभिः चतुर्भिर्धातवः सप्तपञ्चभिः क्षुत्रुडुद्भवः षड्भिर्जरायुणावीतः कुक्षौ भ्रमति दक्षिणे सप्तमे जन्मकर्माणि गतानि स्मरते ऋषिः जगत्यां यानि देवस्य मायया बन्धमात्मनः मातुर्जग्धान्नपानाद्यैरे धत्यातुरसम्मतः आस्ते विण्मूत्रयोर्गर्ते स जन्तुर्जन्तुसम्भवे कृमिभिः क्षतकण्ड्वङ्गः सौकुमार्यात् प्रतिक्षणम् मूर्च्छामाप्नोत्युरुक्लेशस्तत्रत्यैः क्षुधितैर्मुहुः कटुतीक्ष्णोष्णलवणक्षाराम्लादिभिरुल्बणैः मातृभुक्तैरुपस्पृष्टः सर्वाङ्गोत्थितवेदनः उल्बेन संवृतस्तस्मिन्नान्त्रैश्च बहिरावृतः आस्ते कृत्वा शिरः कुक्षौ भुग्नपृष्ठशिरोधरः अकल्पस्वाङ्गचेष्टायां शकुन्त इव पञ्जरे तत्र लब्धस्मृतिर्दैवात् कर्मजन्मशतोद्भवम् स्मरन् दीर्घमनुच्छ्वासं शर्म किन्नाम विन्दते आरभ्य सप्तमान्मासाल्लब्धबोधोऽपि वेपितः नैकत्रास्ते सूतिवातैर्विष्ठा भूरिव सोदरः नाथमानो ऋषिर्भीतः सप्तवध्रिः कृताञ्जलिः स्तुवीततं विक्लवया वाचा येनोदरेऽर्पितः। जीव उवाच तस्योपसन्नमवितुर्जगदिच्छयात्तलीलातनोर्भुवि लसच्चरणारविन्दम् सोऽहं व्रजामि शरणं न कुतो भयं मे येनेदृशी गतिरदर्श्य सतोऽनुरूपा यस्त्वत्र बद्ध इव कर्मभिरावृतात्मा भूतेन्द्रियाशयमयीमवलम्ब्य मायाम् आस्ते विशुद्धमविकारमखण्डबोधमातप्यमानहृदये वसितं तमेमि यः पञ्चभूतरचिते वहितः शरीरे छन्नो यथेन्द्रियगुणार्थविदात्मकोऽहम् तेन विकुण्ठमहिमानमृषिन्तमेनं वन्दे परं प्रकृतिपूरुषयोः पुमांसम् यन्माययोरुगुणकर्मनिबन्धनेऽस्मिन् सांसारिके पथिचरंस्तदतिश्रमेण नष्टस्मृतिः पुनरयं प्रवृणीत लोको युक्त्या कया महदनुग्रहमन्तरेण ज्ञानं यदेतददधात् कतमः स देवस्त्रैकालिकं स्थिरचरेष्वनुवर्तितांशः तञ्जीवकर्मपदवीमनुवर्तमानास्तापत्रयोपशमनाय वयं भजेम देह्यन्यदेहविवरे जठराग्निना सृग्विण्मूत्रकूपपतितो भृशतप्तदेहः इच्छन्नितो विवसितुं गणयन् स्वमासान् निर्वास्यते कृपणधीर्भवता कदा नु येनेदृशीं मतिमसौ दशमास्य ईशसङ्ग्राहितः पुरुदयेन भवादृशेन स्वेनैव तुष्यतु कृतेन स दीननाथः को नाम तत्प्रतिविनाञ्जलिमस्य कुर्यात्
पश्यत्ययन्धिषणया ननु सप्तवध्रिशारीरभेदमशरीरवदस्य देहे यद्दत्तया सतमहं पुरुषं पुराणं पश्ये बहिर्हृदि च चैत्यमिव प्रतीतम् सोऽहं वसन्नपि विभो बहुदुःखवासं गर्भान्न निर्जिगमिषे बहिरन्धकूपे यत्रोपयातमुपसर्पति देवमाया मिथ्यामतिर्यदनुसंसृतिचक्रमे तत् तस्मादहं विगतविक्लव उद्धरिष्ये आत्मानमाशु तमसः सुहृदात्मनैव भूयो यथा व्यसनमेतदनेकरन्ध्रं मामे भविष्यदुपसादितविष्णुपादः भगवानुवाच एवं कृतमतिं गर्भे दशमास्यं सपदृशिं सद्यः क्षिपत्यवाचीनं प्रसूत्यै सूतिमारुतः तेनोपसृष्टः सहसा कृत्वा वाक्षिर आतुरः विनिष्क्रामति कृच्छ्रेण निरुच्छ्वासो गतस्मृतिः पतितो भुव्यसृङ्मूत्रे विष्ठा भूरिव चेष्टते रोरूयति गतज्ञानो विपरीतां गतिं गतः परच्छन्दन्न विदुषा पुष्यमाणो जनेन सह अनभिप्रेतमापन्नः प्रत्याख्यातुमनीश्वरः शायितो शुचिपर्यङ्के जन्तुः स्वेदजदूषिते नेशः कण्डूयनेङ्गानामासनोत्थानचेष्टने तुदन्त्यामत्वचन्दंशामशकामत्कुणादयः रुदन्तं विगतज्ञानं कृमयः कृमिकं यथा सत्त्वेवं शैशवं भुक्त्वा दुःखं पौगण्डमेव च अलब्धाभीप्सितो ज्ञानादिद्धमन्युः शुचार्पितः सह देहेन मानेन वर्धमानेन मन्युना करोति विग्रहं कामी कामिष्वन्ताय चात्मनः भूतैः पञ्चभिरारब्धे देहे देह्यबुधो सकृत् अहं ममेत्यसद्ग्राहां करोति कुमतिर्मतिम् तदर्थं कुरुते कर्म यद्बद्धो याति संसृतिम् तमो विशति यद्बद्धो येनासौ मर्त्यजन्मनि येन यातीदृशं क्लेशमविद्याकर्मबन्धनम् यद्यसद्भिः पथि पुनः शिष्णोदरकृतोद्यमैः आस्थितो रमते जन्तुस्तमो विशति पूर्ववत् सत्यं शौचं दया मौनं बुद्धिः श्रीर्ह्रीर्यशः क्षमा शमो दमो भगश्चेति यत्सङ्गाद्याति संशयम् तेष्वशान्तेषु मूढेषु खण्डितात्मावसायिषु सङ्गन्न कुर्याच्छोच्येषु योषित्क्रीडामृगेषु च न तथास्य भवेन्मोहो बन्धश्चान्यप्रसङ्गतः योषित्सङ्गाद्यथा पुंसां यथा तत्सङ्गि सङ्गतः प्रजापतिस्वान् दुहितरं दृष्ट्वा तद्रूपधर्षितः रोहिद्भूतां सोऽन्वधावदृश्यरूपी गतत्रपः तत्सृष्टिसृष्टसृष्टेषु कोऽन्वखण्डितधीः पुमान् ऋषिन्नारायणमृते योषिन्मय्येहमायया बलं मे पश्य माया या स्त्रीमय्या जयिनो दिशाम् या करोति निजायत्तान् भ्रूविजृम्भेण केवलम् सङ्गन्न कुर्यात् प्रमदासु जातु योगस्य पारं परमारुरुक्षुः मत्सेवया प्रतिलब्धात्मलाभो वदन्ति यान्निरयद्वारमस्य योपयाति शनैर्माया योषिद्देवविनिर्मिता तामीक्षेतात्मनो मृत्युं तृणैः कूपमिवावृतम् यां मन्यते पतिर्मोहान्मन्माया मृषभायतीम् स्त्रीत्वं स्त्रीसङ्गतः प्राप्तां वित्तापत्यगृहप्रदाम् तमात्मनो विजानीयाद्भृत्यापत्यगृहात्मकम् दैवोपसादितं मृत्युं मृगयोर्गायनं यथा देहेन जीवभूतेन लोकाल्लोकमनुव्रजन् भुञ्जान एव कर्माणि करोत्यविरतं पुमान् जीवो यस्यानुगो देहो भूतेन्द्रियमनोमयः
तन्निरोधोऽस्य मरणमाविर्भावस्तु सम्भवः। द्रव्योपलब्धिस्थानस्य द्रव्येक्षा योग्यता यदा तत्पञ्चत्वमहं मानादुत्पत्तिर्द्रव्यदर्शनम्। यथाक्ष्णोर्द्रव्यावयवदर्शना योग्यता यदा तदैव चक्षुषो द्रष्टुर्द्रष्टृत्वं योग्यतानयोः। पुंसो यथैवेन्द्रियाणि विन्दन्ति स्वगतं परम् सुखं दुःखं नान्यगतं तथेषांशाः पृथक् कलाः। आत्मनः केवलं ज्ञानमर्थो देहाद्यसङ्गिनः सुखदुःखादयो भावा न देहस्य न चात्मनः। तस्मान्न कार्यः सन्त्रासो न कार्पण्यन्न सम्भ्रमः बुद्ध्वा जीवगतिं धीरो मुक्तसङ्गश्चरेदिह। सम्यग्दर्शनया बुद्ध्या योगवैराग्ययुक्तया मायाविरचिते लोके चरेद्यस्य कलेवरम्। भगवानुवाच अथ यो गृहमेधीयान् धर्मानेवावसन् गृहे काममर्थं च धर्मं च दोग्धिभूयः पिपर्तितान्। स चापि भगवद्धर्मात् काममूढः पराङ्मुखः यजते क्रतुभिर्देवान् पितॄंश्च श्रद्धयान्वितः। तच्छ्रद्धया क्रान्तमतिः पितृदेवं व्रतः पुमान् गत्वा चान्द्रमसं लोकं सोमपाः पुनरेष्यति। यदा चाहीन्द्रशय्यायां शेतेऽनन्तासनो हरिः तदा लोकालयं यान्ति त एते गृहमेधिनाम्। ये च धर्मं न दुह्यन्ति धीराः कामार्थहेतवे निस्सङ्गान्यस्तकर्माणः प्रशान्ताः शुद्धचेतसः। निवृत्तिधर्मनिरता निर्ममा निरहङ्कृताः स्वधर्माख्येन सत्त्वेन परिशुद्धेन चेतसा। सूर्यद्वारेण ते यान्ति पुरुषं विश्वतोमुखम् परावरेशं प्रकृतिमस्योत्पत्यन्तभावनम्। द्विपरार्धावसाने यः प्रलयो ब्रह्मणस्तु ते तावदध्यासते लोके परस्य परिचिन्तकाः। मां भो नलानिलवियन्मन इन्द्रियार्थभूतादिभिः परिवृतः प्रतिसञ्जिहीर्षुः। अव्याकृतं विशति यर्हि गुणत्रयात्मा कालं परं समनुभूय परस्वयंभूः। एवं परेत्य भगवन्तमनुप्रविष्टा ये योगिनो जितमरुन्मनसो विरागाः तेनैव साकममृतं पुरुषं पुराणं ब्रह्मप्रधानमुपयान्त्यगताभिमानाः। आद्यस्थिरचराणां यो वेदगर्भः सहर्षिभिः योगेश्वरैः कुमाराद्यैः सिद्धैर्योगप्रवर्तकैः। भेददृष्ट्याभिमानेन निस्सङ्गेनापि कर्मणा कर्तृत्वात् सगुणं ब्रह्म पुरुषं पुरुषर्षभम्। ससङ्गत्य पुनः काले कालेनेश्वरमूर्तिना जाते गुणव्यतिकरे यथा पूर्वं प्रजायते। ऐश्वर्यं पारमेष्ठ्यं यत्तेऽपि धर्मविनिर्मितम् निषेव्य पुनरायान्ति गुणव्यतिकरे सति। अथ तं सर्वभूतानां हृत्पद्मेषु कृतालयम् श्रुतानुभावं शरणं व्रजभावेन भामिनि। ये त्विहासक्तमनसः कर्मसु श्रद्धयान्विताः कुर्वन्त्यप्रतिषिद्धानि नित्यान्यपि च कृत्स्नशः। रजसा कुण्ठमनसः कामात्मानो जितेन्द्रियाः पितॄन् यजन्त्यनुदिनं गृहेष्वभिरताशयाः। त्रैवर्गिकास्ते पुरुषा विमुखा हरिमेधसः कथायां कथनीयोरुविक्रमस्य मधुद्विषः। नूनं दैवेन विहता ये त्वच्युतकथासुधाम् हित्वा शृण्वन्त्यसद्गाथाः पुरेशमिव विड्भुजः। दक्षिणेन पथार्यं नः पितृलोकं व्रजन्ति ते प्रजायान्तु प्रजायन्ते श्मशानान्तक्रियाकृतः। ततस्ते क्षीणसुकृताः पुनर्लोकमिमं सति
पतन्ति विवशा देवैः सद्यो विभ्रंशितोदयाः तस्मात् त्वं सर्वभावेन भजस्व परमेष्ठिनम् तद्गुणाश्रयया भक्त्या भजनीयपदाम्बुजम् वासुदेवे भगवति भक्तियोगः प्रचोदितः जनयत्याशु वैराग्यं ज्ञानं यद्ब्रह्मदर्शनम् यदास्य चित्तमर्थेषु समेष्विन्द्रियवृत्तिभिः न विगृह्णाति वैषम्यं प्रियमप्रियमप्युत स तदैवात्मनात्मानं निस्सङ्गं समदर्शिनम् हेयोपादेयरहितमारूढपदमीक्षते ज्ञानमात्रं परं ब्रह्म परमात्मेश्वरः पुमान् दृश्यादिभिः पृथग्भावैर्भगवानेक ईयते एतावानेव योगेन समग्रेणेह योगिनः युज्यते भिमतो ह्यर्थो यदसङ्गस्तु कृत्स्नशः ज्ञानमेकं पराचीनैरिन्द्रियैर्ब्रह्म निर्गुणम् अवभात्यर्थरूपेण भ्रान्त्या शब्दादिधर्मिणाम् यथा महानहङ्कारस्त्रिवृत्पञ्चविधः स्वराट् एकादशविधस्तस्य वपुरण्डं जगद्यतः एतद्वै श्रद्धया भक्त्या योगाभ्यासेन नित्यशः समाहितात्मा निस्सङ्गो विरक्तः परिपश्यति इत्येतत् कथितं गुरुविज्ञानं तद्ब्रह्मदर्शनम् येनैव बुध्यते तत्त्वं प्रकृतेः पुरुषस्य च ज्ञानं योगश्च मन्निष्ठो नैर्गुण्यो भक्तिलक्षणः द्वयोरप्येक एवार्थो भगवच्छब्दलक्षणः यथेन्द्रियैः पृथक्चारैरर्थो बहुगुणाश्रयः एको नानेयते तद्वद्भगवाञ्छास्त्रवर्त्मभिः क्रियया क्रतुभिर्दानैस्तपस्वाध्यायदर्शनैः आत्मेन्द्रियजयेनापि सन्न्यासेन च कर्मणाम् योगेन विविधांशेन भक्तियोगेन चैव हि धर्मेणोभयचिह्नेन यः प्रवृत्तिनिवृत्तिमान् आत्मतत्त्वावबोधेन वैराग्येण दृढेन च ईयते भगवानेभिः सगुणो निर्गुणस्वदृक् प्रावोचं भक्तियोगस्य स्वरूपं ते चतुर्विधम् कालस्य चाव्यक्तगतेर्योऽन्तर्धावति जन्तुषु जीवस्य संसृतिर्बह्वीरविद्याकर्मनिर्मिताः या स्वयं प्रविशन्नात्मा न वेद गतिमात्मनः नैतत्खलायोपदिशेन्ना विनीताय कर्हिचित् न स्तब्धाय न भिन्नाय नैव धर्मध्वजाय च न लोलुपायोपदिशेन्न गृहारूढचेतसे नाभक्ताय च मे जातु न मद्भक्तद्विषामपि श्रद्दधानाय भक्ताय विनीतायानसूयवे भूतेषु कृतमैत्राय शुश्रूषाभिरताय च बहिर्जातविरागाय शान्तचित्ताय दीयते निर्मत्सराय शुचये यस्याहं प्रेयसां प्रियः य इदं शृणुयादम्बः श्रद्धया पुरुषः सुकृत् यो वाभिधत्ते मच्चित्तः स ह्येति पदवीं च मे मैत्रेय उवाच एवं निशम्य कपिलस्य वचो जनित्री सा कर्दमस्य दयिता किल देवहूतिः विस्रस्तमोहपटला तमभिप्रणम्य तुष्टावतत्त्वविषयाखिलसिद्धभूमिम् देवहूतिरुवाच स्थाप्ययान्ते सलिलेशयानं भूतेन्द्रियार्थात्ममयं वपुस्ते गुणप्रवाहं सदशेषबीजं दध्यौ स्वयं यज्जठराब्जजातः स एव विश्वस्य भवान् विधत्ते गुणप्रवाहेषु विभक्तवीर्यः सर्गाद्यनीहो वितथाभिसन्धिरात्मेश्वरो तर्क्यसहस्रशक्तिः सत्वं भृतो मे जठरेण नाथ कथन्नु यस्योदर एतदासीत् विश्वं युगान्ते वटपत्र एकश्येते स्म मायाशिशुरङ्घ्रिपानः
त्वन्देहतन्त्रः प्रशमाय पाप्मनान्निदेशभाजाञ्च विभो विभूतये यथावतारास्तव सूकरादयस्तथायमप्यात्मपथोपलब्धये यन्नामधेयश्रवणानुकीर्तनाद्यत्प्रह्वणाद्यत्स्मरणादपि क्वचित् श्वादोऽपि सद्यः सवनाय कल्पते कुतः पुनस्ते भगवन्नुदर्शनात् अहो बतश्वपचोतो गरीयान्यज्जिह्वाग्रे वर्तते नाम तुभ्यम् ते पुस्तपस्ते जुहुवुः सस्नुरार्याः ब्रह्मानूचुर्नाम गृह्णन्ति ये ते तन्त्वाद्धाहं ब्रह्मपरं पुमांसं प्रत्यक्स्रोतस्यात्मनि संविभाव्यम् स्वतेजसाध्वस्तगुणप्रवाहं वन्दे विष्णुं कपिलं वेदगर्भम् मैत्रेय उवाच ईडितो भगवानेवं कपिलाख्यः परः पुमान् वाचा विक्लवयेत्याह मातरं मातृवत्सलः भगवानुवाच मार्गेणानेन मातस्ते सुसेव्येनोदितेन मे आस्थितेन परां काष्ठामचिरादवरोत्स्यसि श्रद्धत्स्वैतन्मतं मह्यं जुष्टं यद्ब्रह्मवादिभिः येन मामभयं यायान्मृत्युमृच्छन्त्यतद्विदः मैत्रेय उवाच इति प्रदर्श्य भगवानुशतीमात्मनो गतिम् स्वमात्रा ब्रह्मवादिन्या कपिलोऽनुमतो ययौ सा चापि तनयोक्तेन योगादेशेन योगयोक् तस्मिन्नाश्रम आसीना सरस्वत्याः समाहिता अभीक्ष्णावगाह कपिशान् जटिलान् कुटिलालकान् आत्मानञ्चोग्रतपसा बिभ्रती चीरिणं कृशम् प्रजापतेः कर्दमस्य तपो योगविजृम्भितम् स्वगार्हस्थ्यमनौपम्यं प्रार्थ्यं वैमानिकैरपि पयःफेन निभाष्यय्यादान्ता रुक्मपरिच्छदाः आसनानि च हैमानि सुस्पर्शास्तरणानि च स्वच्छस्फटिककुड्येषु महामरकतेषु च रत्नदीपार्चिशोभान्ति ललनारत्नसंयुताः गृहोद्यानं कुसुमितैरम्यं बह्वमरद्रुमैः कूजद्विहङ्गमिथुनं गायन्मत्तमधुव्रतम् यत्र प्रविष्टमात्मानं विबुधानुचरा जगुः वाप्यामुत्पलगन्धिन्यां कर्दमेनोपलालितम् हित्वा तदीप्सिततममप्याखण्डलयोषिताम् किञ्चिच्चकारवदनं पुत्रविश्लेषणातुरा वनं प्रव्रजिते पत्यावपत्यविरहातुरा ज्ञाततत्त्वाप्यभून्नष्टवत्सा गौरिववत्सला तमेव ध्यायती देवमपत्यं कपिलं हरिं बभूवा विरतोत्साहा निःस्पृहा तादृशे गृहे ध्यायती भगवद्रूपं यदाह ध्यानगोचरम् सुतं प्रसन्नवदनं समस्तव्यस्तचिन्तया भक्तिप्रवाहयोगेन वैराग्येण बलीयसा युक्तानुष्ठानजातेन ज्ञानेन ब्रह्महेतुना विशुद्धेन तदात्मानमात्मना विश्वतोमुखम् स्वानुभूत्यातिरोभूतमाया गुणविशेषणम् ब्रह्मण्यवस्थितमतिर्भगवत्यात्मसंश्रये निवृत्तजीवोपाधित्वाद्वीतक्लेशाप्तनिर्वृतिः नित्यरूढसमाधित्वात्परावृत्तगुणभ्रमा न सस्मारतदात्मानं स्वप्नदृष्टमिवोत्थितः तद्देहः परतः पोष्योऽप्यकृशश्चाध्यसम्भवात् बभौ मलैरवच्छन्नः स धूम इव पावकः स्वाङ्गन्तपोयोगमयं मुक्तकेशं गताम्बरम् दैवगुप्तं न बुबुधे वासुदेवप्रविष्टधीः एवं सा कपिलोक्तेन मार्गेणाविरहं परम् आत्मानं ब्रह्मनिर्वाणं भगवन्तमवापः तद्वीरासीत् पुण्यतमं क्षेत्रं त्रैलोक्यविश्रुतम् नाम्ना सिद्धपदं यत्र सा संसिद्धिमुपेयुषी
तस्यास्तद्योगविधुतमाशु मर्त्यमभूत्सरेत् स्रोतसां प्रवरा सौम्यसिद्धिदा सिद्धसेविता कपिलोऽपि महायोगी भगवान् पितुराश्रमात् मातरं समनुज्ञाप्य प्रागुदीचीन्दिशं ययौ सिद्धचारणगन्धर्वैर्मुनिभिश्चाप्सरो गणैः स्तूयमानः समुद्रेण दत्तार्हणनिकेतनः आस्ते योगं समास्थाय साङ्ख्याचार्यैरभिष्टुतः सिद्धगन्धर्वमुख्यैश्च देवैश्चापि प्रपूजितः त्रयाणामपि लोकानामुपशान्त्यै समाहितः मैत्रेय उवाच एतन्निगदितं तात यत्पृष्टोऽहं त्वया नघ कपिलस्य च संवादो देवहूत्याश्च पावनः यैदमनुशृणोति योऽभिधत्ते कपिलमुनेर्मतमात्मयोगगुह्यम् भगवति कृतधीः सुपर्णकेतावुपलभते भगवत्पदारविन्दम्